भवतु शुभं भवतु शुभं भवतु। ओम रं वैश्वानर जातवेद इहावह लोहिताक्ष सदायुधं यज्ञनारायणाय। ओम भूर्भुवः स्वः ओं त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युर्मुक्षमृतात् स्वाहा। इदं अम्बिकायै। ओम आकृष्टेन रजसा वर्तमान निवेशन नमसं मर्त्यं च हिरण्येन सवितरसनं दिवजातु भुवनानि पश्यन् स्वाहा। इदं सूर्यनारायणाय। ओम भूर्भुवः स्वः ओं नमः सूर्यनारायणाय स्वाहा। इदं सूर्यनारायणाय। ओम आदित्यादि नवग्रहेभ्यः स्वाहा। इदं नवग्रहेभ्यः। ओम आदित्यादि नवग्रहेभ्यः स्वाहा। इदं नवग्रहेभ्यः। ओम आदित्यादि नवग्रहेभ्यः स्वाहा। इदं नवग्रहेभ्यः। ओम भूर्भुवः स्वः ओं ओं। ओम व्रतेन दीक्षामाप्नु दीक्षया प्रतिदक्षिणं दक्षिणं सुखमाप्नुते सुभयं सत्यमाप्यते। ଗାଡ଼ିରେ ବାନ୍ଧ। ओम भूर्भुवः स्वः ओम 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 नगर व्रतेन दीक्षामाप्नुति दीक्षया प्रतिदक्षिणं दक्षिणं सुखमाप्नुते सत्यमाप्यते। ନୀଳ ଗାଡ଼ି, ଏଇଟା ନାଲି ଗାଡ଼ି, ଏଇଟା ହଳଦିଆ ଗାଡ଼ି। ନୀଳ ଗାଡ଼ି। ସୋନାଲିକାରେ ବାନ୍ଧିବୁ ନାଲିଆଟା। ହଁ। ତୁ ବାନ୍ଧି ପାରିବୁ? ବାନ୍ଧିବୁନି, ବାନ୍ଧି। ଆରେ ବଢିଆ ହୁଏ। ଲମ୍ବା ଆଉ ଜୟ ଶ୍ରୀ ରାମ। ନିଅ। ମହାଲକ୍ଷ୍ମୀ। विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। इदं महालक्ष्मी तन्नो लक्ष्मी प्रचोदयात् स्वाहा। इदं महालक्ष्मी दिव्यै। ओम पद्मवासिनी महालक्ष्मी दिव्यै। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मूर्तिमूर्ति नमाम्यहं स्वाहा। इदं लक्ष्मीनृसिंहाभ्यं। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मूर्तिमूर्ति नमाम्यहं स्वाहा। इदं लक्ष्मीनृसिंहाभ्यं। ओम उग्रं वीरं महाविष्णुराय स्वाहा। इदं दशावताराय। ओम दशावताराय स्वाहा। इदं दशावताराय। ओम दशमहाविद्यायै स्वाहा। इदं दशमहाविद्यायै। ओम दशमहाविद्यायै स्वाहा। इदं दशमहाविद्यायै। ओम भूर्भुवः स्वः ओम ऐं ह्रीं श्रीं କଣ ହେଲା? ओम नागुर महापुरुषाय स्वाहा। नागुर महापुरुषाय। ओम क्लीं कृष्णाय गोविंदाय गोविंदवल्लभाय स्वाहा। इदं मदन मोहनाय। ओम धवळेश्वराय अस्वानागेभ्यो स्वाहा। अस्वानागेभ्यः पद्मादिनागपत्नीभ्यः स्वाहा। नागपत्नीभ्यः ओम इन्द्राय स्वाहा। इदं इन्द्राय। ओम अग्नये स्वाहा। इदं वायवे। ओम कुबेराय स्वाहा। इदं कुबेराय। ओम कुबेराय स्वाहा। इदं कुबेराय। ओम ईशानाय स्वाहा। इदं ईशानाय। ओम ब्रह्मणे स्वाहा। इदं ब्रह्मणे। ओम अनन्ताय स्वाहा। इदं अनन्ताय। ओम भूर्भुवः स्वः प्रत्यादश विषेभ्यो देवेभ्यो स्वाहा। इदं दश विषेभ्यो देवेभ्यः। ओम भूर्भुवः स्वपराय स्वाहा। इदम् अष्टक्षेत्रपराय। ओम ध्रुवादि अष्टवसुभ्यः स्वाहा। इदम् अष्टवसुभ्यः। ओम पञ्चदशतिथिभ्यः स्वाहा। इदं तिथिभ्यः। ओम सप्तविंशति नक्षत्रेभ्यः स्वाहा। इदं नक्षत्रेभ्यः। ओम भूर्भुवः स्वः अयनाभ्यं स्वाहा। इदम् अयनाभ्यं। ओम सप्तसागर।